भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषरूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राख्यमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलं सद्यो जाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भो यः पठेन्मङ्गलाष्टकं महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। ॐ नमः शिवाय। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषरूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राख्यमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलं सद्यो जाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भो यः पठेन्मङ्गलाष्टकं महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। ॐ नमः शिवाय। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषरूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राख्यमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो
नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलं सद्यो जाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भो यः पठेन्मङ्गलाष्टकं महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। ॐ नमः शिवाय। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषरूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राख्यमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलं सद्यो जाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भो यः पठेन्मङ्गलाष्टकं महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। ॐ नमः शिवाय। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलं वृषरूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलं भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राख्यमालभूषाय व्योमकेशाय मङ्गलं सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलं मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलं गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलं सद्यो जाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलं सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलं श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदं तस्याभीष्टप्रदं शम्भो यः पठेन्मङ्गलाष्टकं महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। ॐ नमः शिवाय। भवाय चन्द्रचूडाय
निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषरूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राख्यमालभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलम् सद्यो जाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदम् तस्याभीष्टप्रदं शम्भो यः पठेन्मङ्गलाष्टकं महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। ॐ नमः शिवाय। भवाय चन्द्रचूडाय निर्गुणाय गुणात्मने कालकालाय रुद्राय नीलग्रीवाय मङ्गलम् वृषरूढाय भीमाय व्याघ्रचर्माम्बराय च पशूनां पतये तुभ्यं गौरीकान्ताय मङ्गलम् भस्मोद्धूलितदेहाय नागयज्ञोपवीतिने रुद्राख्यमालभूषाय व्योमकेशाय मङ्गलम् सूर्यचन्द्राग्निनेत्राय नमः कैलासवासिने सच्चिदानन्दरूपाय प्रमथेशाय मङ्गलम् मृत्युञ्जयाय साम्बाय सृष्टिस्थित्यन्तकारिणे त्र्यम्बकाय शान्ताय त्रिलोकेशाय मङ्गलम् गङ्गाधराय सोमाय नमो हरिहरात्मने उग्राय त्रिपुराग्नाय वामदेवाय मङ्गलम् सद्यो जाताय सर्वाय भव्यज्ञानप्रदायिने ईशानाय नमस्तुभ्यं पञ्चवक्त्राय मङ्गलम् सदाशिवस्वरूपाय नमस्तपुरुषाय च अघोराय च घोराय महादेवाय मङ्गलम् श्रीचामुण्डा प्रेरितेन रचितं मङ्गलास्पदम् तस्याभीष्टप्रदं शम्भो यः पठेन्मङ्गलाष्टकं महादेवस्य देवस्य यः पठेन्मङ्गलाष्टकं सर्वर्थसिद्धिमाप्नोति स सायुज्यं ततः परम्। ॐ नमः शिवाय।